इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः दीपकः सौलंकी। आदौ मुख्य वार्ताः। G20 समूहस्य वित्त आनुपदिके संयुक्त वित्त स्वास्थ्य कार्यबलस्य प्रथमा गोष्ठी अद्य आभासी माध्यमेन भविष्यति। सर्वकारेण देशे 21 हरित क्षेत्रक विमानस्थानकानां स्थापनायै सैद्धान्तिकम् अनुमोदनं प्रदत्तम्। संयुक्तराष्ट्रस्य महासचिवः एंटोनियो गुटरेसेन स्वोद्बोधने उक्तं यत् सुरक्षा परिषदि नवसदस्यानां नियोगस्य वार्ता गभीरतया संस्थापितम् अस्ति। अपि च क्रीडा वार्तासु, महिला क्रिकेट स्पर्धायां भारत ऑस्ट्रेलिया देशयोर्मध्ये पञ्चस्पर्धात्मिका श्रृंखलायाः अन्तिमं 20-20 अन्ताराष्ट्रिय स्पर्धा अद्य मुम्बय्याः ब्रेबोन क्रीडांगणे भविष्यति। 2022 वर्षस्य खेलो इंडिया यूथ गेम्स इति क्रीडा कार्यक्रमः अद्य ओडिशायाः भुवनेश्वर नगरे कलिंग हॉकी क्रीडांगणे आरभ्यते। इदानीं वार्ताः विस्तरेण। G20 समूहस्य वित्त आनुपदिके संयुक्त वित्त स्वास्थ्य कार्यबलस्य प्रथमा गोष्ठी अद्य आभासी माध्यमेन भविष्यति। ध्यायते यत् गतसप्ताहे बेंगलुरु नगरे संजातौ वित्तमन्त्रिणां केन्द्रीय मुद्रा कोष अध्यक्षाणां च गोष्ठी, आधारभूत संरचना समूहस्य गोष्ठी चेत्येतयोः गोष्ठ्योः पुरस्सरं भारतस्य G20 अध्यक्षतायां वित्त आनुपदिकस्य एषा तृतीया गोष्ठी वर्तते। गतवर्षे रोम नगरे G20 नेतृणां शिखर सम्मेलने वित्त स्वास्थ्य कार्यबलस्य स्थापना अभवत्। अस्य कार्यबलस्य स्थापनायाः मूलोद्देश्यः वैश्विक महामार्याः निवारणाय निदान दक्षतायै प्रतिक्रियायै चर्चा वैश्विक सहयोगः च अस्ति। सर्वकारेण देशे 21 हरित क्षेत्रक विमानस्थानकानां स्थापनायै सैद्धान्तिकम् अनुमोदनं प्रदत्तम्। सम्प्रति यावत् 9 हरित क्षेत्रकाणि विमानस्थानकानि कार्यरतानि जातानि। अथ अस्मिन् मासस्य 11 दिनांके गोवा राज्यस्य मोपा नगरे 10 हरित क्षेत्रकं विमानस्थानकस्य उद्घाटनम् अपि जातम्। इयं सूचना नागरिक विमानन राज्यमंत्री जनरल VK सिंहेन अधिगता। संयुक्तराष्ट्रस्य महासचिवः एंटोनियो गुटरेसेन स्वोद्बोधने सुरक्षा परिषदः अवरुद्धानां निवर्तनानां कृते आशां ध्वनितम्। उक्तं च यत् सुरक्षा परिषदि नवसदस्यानां नियोगस्य वार्ता गभीरतया संस्थापितम् अस्ति। श्रीगुटरेस उक्तवान् यत् परिषदः 5 4 सदस्याः परिषदि 9 नियोगस्य समर्थनं कुर्वन्ति। केवलं चीनदेशं परिषदि संशोधनस्य निवर्तनस्य प्रतिकारं कुर्वन्नस्ति। 2022 वर्षस्य खेलो इंडिया यूथ गेम्स इति क्रीडा कार्यक्रमः अद्य ओडिशायाः भुवनेश्वर नगरे कलिंग हॉकी क्रीडांगणे आरभ्यते। अस्मिन् स्पर्धायां 12 शीर्षस्थानस्य कृते द्वन्द्वं करिष्यति। इयं स्पर्धा अस्मिन् मासस्य 20 30 दिनांकपर्यन्तं भविष्यति। महिला क्रिकेट स्पर्धायां भारत ऑस्ट्रेलिया देशयोर्मध्ये पञ्चस्पर्धात्मिका श्रृंखलायाः अन्तिमं 20-20 अन्ताराष्ट्रिय स्पर्धा अद्य मुम्बय्याः ब्रेबोन क्रीडांगणे भविष्यति। सुदूर समुद्रेषु अवैध गतिविधिः निवारणाय विशेषोपबन्धनं निर्माणाय लोकसभायां सामुद्रिक चौर कार्यरोधि विधेयकं 20-21 स्वीकृतम्। स्वीकृति पुरस्सरं विधेयकमिदं सुदूर समुद्रेषु चौर निवारक कार्येभ्यः भारतीय प्राधिकरणान् शक्तिं प्रददाति। इति वार्ताः।